श्रीपञ्चमुखी हनुमत्कवचम्। ॐ श्रीपञ्चवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पञ्चमुखविराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्तिः, क्रौं कीलकं, क्रौं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि, शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं, पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्, अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं, पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतन्तनम्, उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगाकृन्तनम्, ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं, येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं, खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं, मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं, विन्धिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्, एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं, सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं, पञ्चाशमच्युतमनेकविचित्रवर्णवक्त्रं, शशाङ्कशिखरं कपिराजवर्यं, पीताम्बरादिमुकुटैरूपशोभिताङ्गं, पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं, शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले, यदि नश्यति नश्यति शत्रुकुलं, यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते। पञ्चवदनायूर्ध्वमुखाय हयग्रीवाय सकलजन्वशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनासुत इति कीलकं श्रीरामदूत हनुमत् प्रसादसिद्ध्यर्थे जपे विनियोगः। वन्दे वानर नारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशादृंहलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकल ब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्य प्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहित रामवरप्रसादाय षड्प्रयोगागम पञ्चमुखवीर हनुमन् मन्त्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुं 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 आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पञ्चमुखवीर हनुमते परयन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं ङं चं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं लं सं स्वाहा इति दिग्बन्धः। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यमिष्टकामार्थसिद्धये नववारं पठे नित्यं राजभोगमवाप्नुयात्। 10 वारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तस्य महाव्याधादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वमामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोलङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्री पंचमुखी हनुमद कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमन् मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रौं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राक्रालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगाकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं विन्धिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोर्ध्वमुखाय हयग्रीवाय सकलजन्वशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुखहनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनासुत इति कीलकं श्रीरामदूत हनुमत् प्रसादसिद्ध्यर्थे जपे विनियोगः। वन्दे वानर नारसिंह खगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकल ब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्य प्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहित रामवरप्रसादाय षड्प्रयोगागम पञ्चमुखवीर हनुमन् मन्त्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुं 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 आकर्षित। सकलसम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पञ्चमुखवीरहनुमते परयन्त्रपरतन्त्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं ङं चं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं लं सं स्वाहा इति दिग्बन्धः। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं, चतुर्वारं पठे नित्यं सर्वरोगनिवारणं, पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं, षड्वारं च पठे नित्यं सर्वदेववशङ्करं, सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्, अष्टवारं पठे नित्यमिष्टकामार्थसिद्धये, नववारं पठे नित्यं राजभोगमवाप्नुयात्, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं, रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तस्य महाव्याधादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् सर्वत्र विजयी भवेत्। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च। सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वमामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्रीपञ्चमुखी हनुमत्कवचम्। ॐ श्रीपञ्चवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पञ्चमुख हनुमन्मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रौं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं। सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राक्रालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगाकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं विन्धिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पंचवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पंचवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पंचवदनायोत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पंचवदनायोर्ध्वमुखाय हयग्रीवाय सकलजन्वशङ्कराय स्वाहा। ॐ अस्य श्री पंचमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पंचमुखवीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनासुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। वन्दे वानर नारसिंह खगराट क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खड्वाङ्गं फणिभूरुहं दशभुजं। सर्वारिवीरापहम्। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकल ब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकविसैन्य प्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहित रामवरप्रसादाय षड्प्रयोगागम पंचमुखवीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट स्वाहा। ॐ हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुं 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धं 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 शत्रुस्तंभनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पंचमुखवीर हनुमते परयंत्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं ङं चं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं लं सं स्वाहा इति दिग्बन्धः। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यमिष्टकामार्थसिद्धये नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तस्य महाव्याधादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते। महाबलाय वीराय चिरञ्जीविन उद्धृते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक। यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं। हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वमामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां। महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते। नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने। भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च। वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु। नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोलङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्री पंचमुखी हनुमत् कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमन् मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रौं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राक्रालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगाकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं विन्धिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोर्ध्वमुखाय हयग्रीवाय सकलजन्वशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुखहनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनासुत इति कीलकं श्रीरामदूत हनुमत् प्रसादसिद्ध्यर्थे जपे विनियोगः। वन्दे वानर नारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकल ब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्य प्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहित रामवरप्रसादाय षड्प्रयोगागम पञ्चमुखवीर हनुमन् मन्त्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुं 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 आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पञ्चमुखवीर हनुमते परयन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं ङं चं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं लं सं स्वाहा इति दिग्बन्धः। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणम्। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं। चतुर्वारं पठे नित्यं सर्वरोगनिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेववशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धये। नववारं पठे नित्यं राजभोगमवाप्नुयात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तस्य महाव्याधादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोलङ्घितमहाब्धये बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषी त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। श्री ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टौ ददासि साम्राज्यं हृष्टौ हर्षि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वमामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभिहृते। महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून् नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्।